उवाच धर्मक्षेत्रे कुरुक्षेत्रे सामवेदयुयुत्सव मामका पाण्डवश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजवाचमब्रवीत् पश्यैतं बन्धुपुत्राणाम् आचार्यं महतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता अत्रासुरमहेश्वास भीमार्जुनसमायुधि युयुधानो विरतश्च द्रुपदश्च महारथा दृष्टकेतुश्चकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवा युधामन्युश्च विक्रान्त उत्तमौजश्च वीर्यवान् सौभद्रोपदेयश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तमा नयकाममसन्न्यास्य सम्यग्रतं तमभिद्यते भवन् भीष्मश्च कामश्च कृपश्च समितिं जय अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च अन्ये च बहवः सूरा मदर्थे त्यक्तजीविता नानाशस्त्रप्रभारन् सर्वयुद्धे विशारदा अपर्याप्तं तदस्माकं बालं विश्वासमिदं पर्याप्तं त्रिभवेतेषां बालं भीमाभिमर्शितम् अयानेषु च सर्वेषु यथा भगम् अवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजानयमर्षं कुरु वृद्धा पितामह सिंहानदं विनद्योचे शङ्खं दद्मो प्रपातकम् तथा शङ्खश्च वीर्यश्च पनवानकगो मुख्य सहस्रैवाव्यव्यमितैः सदस्तुतुमलोऽभवत् ततः श्वेते रथैर्युक्ते महति सन्दने स्थितो माधव पाण्डवश्चैव दिव्यो शङ्को प्रमद्दतु पंचजन्यं ऋषिकेशो देवदाता धनञ्जय चन्द्रं दद्मो महाशङ्खं भीमकर्मा विप्रोदर अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषा मणिपुष्पकः विश्वासासि कन्दी च महारथ दृष्टद्युम्न विराटश्च सत्यकिष्टा पराजितः द्रुपदो च परेतश्च सर्वशः पृथिवीपते सभद्रश्च महाबाहो शङ्खं दद्मो पृथक् पृथक् सघोषो धर्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमलो व्यानिनादयन् अथा व्यवस्थितान् दृष्ट्वा धर्तराष्ट्रान् कपिध्वजा प्रवृत्ते शास्त्रसम्पाते धनुरुद्यम पाण्डव ऋषिकेशं तदा वाक्यमिदं महामहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रतं सपायमेक्षुता यावदेतन्निरीक्षेषेऽहं स्थितं कैर्मया सह योधाव्यम् अस्मिन् रणसमुद्यमे युत्सामनम् अवेक्षेऽहं ययेतेऽत्र समागतः धृतराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियः चिकीर्षव संजय उवाच एवम् उक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणा प्रमुखाता सर्वेषां च महीक्षितम् उवाच पार्थ पश्येतं समवेतं कुरुनिति तत्र पश्चात् स्थितं पार्थ पितॄन्नता पितामहान् आचार्यं मातुलं भ्रातॄन् पुत्रं पौत्रं सखींस्तथा स्वसुरं सुदृशं हेवा सेनयोरुभयोरपि तं समीक्ष्य ससोतेया सर्वं कन्दुन् कृपया परिवायिष्ठो विषिदमिदमब्रवीत् उवाच दृष्ट्वेतं स्वजनं कृष्ण युयुत्सं समुत्थितं सीदन्ति मामगत्राणि मुखं च परिशुष्यति विपस्सु च शरीरे मे रोमहर्षश्च जायते गन्धीवं संसति हस्तात् त्वच्चैव परिधायते न च सुक्तं प्रमदीव च मे मनः निमितानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न कंक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो रजेन गोविन्द किं भोगैर्जीवितेन वा येषां मते कथितं नो राज्यं भोगसुखानि च तामेव श्रीराजुदे प्रणंश्च त्यक्तधानि च आचार्या पितरा पुत्रस्तथैव च पितामहः जुलास्वरुषा पौत्राश्च न सम्बन्धितस्तथा
एतन्नाहन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु भयितु नियत्यदर्शयस्नात्न पापं विवश्ययदास्मान् न त्वेनम् तस्मान्नारापयं बन्तुं धर्तराष्ट्रं च बान्धवां स्वजनं हि कथं गत्वा सुखिनः सममाधव यद्यपि ते न पश्यन्ति लोभोपतचेतसा कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान् निवर्तितुं कुलक्षय कृतं दोषं प्रपश्यादिविरार्जन कुलक्षये प्रणश्यन्ति कुलधर्म सनातन धर्मे नष्टे कुलं कृष्णम् अधर्मो विभयत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलश्रिया स्त्रीषु दुष्टासु वर्ष्णेया जयते वर्णशङ्कर शङ्करो नरकायेव कुलज्ञानं कुलशैष पतन्ति पितरो येषां क्रिया दोषेरेते कुलज्ञानं वर्णशङ्करकारके उत्सज्यन्ते जति धर्म कुलधर्मश्च सत्स्वता उत्सानकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवत्यतनुशश्रुमा अहो भाता भवत्पापं कर्तुं यशसिता वयं यद्राजशुकलोभेन हन्तुं स्वजनमुद्यहारम् अशस्त्रं शस्त्रपाणया दर्शरष्टरनैहञ्चुस्तन्मे क्षेत्रमनभवेत् संजय उवाच एवम् उक्त्वार्जुन शङ्के रतोपष्ट उपाश्रित विसृज्य सशरं चापं शोकं सविघ्नमानसा उवाच तं तथा कृपयश्रितम् अश्रुपूर्णकुलेक्षण विषीदन्तीमिदं वाक्यम् उवाच मधुसूदन श्रीभगवानुवाच कुतस्त्वकश्मलमिदं विषमे समुपस्थितम् अनर्न्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन कैव्यम् अस्माकमापार्ता नेतत्तयुपद्यते शूद्रं विधाय दौर्बल्यं त्यक्तोष्ठिता प्रपादत अर्जुन उवाच कातं भीष्ममहं शङ्के द्रोणं च मधुसूदन ईशुभिः परितुष्यामि पूजात् हरिसूदन गुरुन्नाहत्वनीमानुभावान् श्रेयो भोक्तुं भिक्षम् अपि अलोके अर्थत्वकामश्चु गुरुं ह्यैव भुञ्जीय भोगं रुधिराप्रधिग्धं न चेतद्विद्मकारं न गरीयो यनेव अत्वना जीवितसमस्तिवष्टितप्रमुक्तिदष्टरष्ट्रः कर्पण्यदोषपातस्वभावा पृच्छामि त्वं धर्मसमुद्यचेता यच्छ्रेयसान्निश्चितं ब्रूमिशस्यहं चदिमं तं त्रपानं न हि प्रपश्यामि मम पानुद्यत् चयुषकं दयाम् आवप्य भूमवस्वप्नं हृदं चं सुरानम् अपि च तीर्थम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुदाकेशा परन्तप नयोश्च इति गोविन्दम् उक्त्वा तुष्टिं बहुददा तम् उवाच ऋषिकेशा प्रहसम् इव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचा श्रीभगवानुवाच आशोच्यम् अवशोचन्स्त्वा प्रज्ञावदंश्च शासि गताशुम् अगताशुं च ननो शोचन्ति पण्डिता न त्वैवं यतुनाशं न त्वं मेने न चैव न भविष्यामः सर्वे वयम् अतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मूयति मात्रा स्पर्शस्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यस्तं तितिक्षश्च भारत यां हि न वयं त्यजते पुरुषं पुरुषार्षभ समादुःखसुखं धीरां सो कल्पते नाशातो विद्यते भावो न भवो विद्यते शता उभयोरपि दृष्टोऽन्तश्चनयसो तत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशमव्ययस्य न शिक्षित कर्तुमात्तैः अन्तवन्तः हि मे देहा नित्यशोकशरीरिणा अनाशिनो प्रमेष्यास तस्मद्युजस्य भारत या एनं वेति अन्तारं यश्चैनं मन्यते हतम् उभूतो न विजानीतो नयमान्ति न हन्त्यते नयते म्रियते वा कदाचिन् नयं भूत्वा भवित नाभावः आजो नित्यशतोऽयं पुराणो नान्यन्ते अन्यमाने शरीरे वेदाविशानिनं नित्यं य एनम् अजमव्ययम् कथं सा पुरुषा पर्ता कं वदति
अशंसृजीर्णानि जता विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संज्ञानि नवानि देहि नैनं छिदन्ति शस्त्राणि नैनं ददाति पावका न चैनं क्लेवदं व्यभो न शोषति मधुता अचेद्योऽयम् अधायतं नित्यसर्वगतस्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मदेव विद्वेदं ननुशोषितं हर्षि आताचीनं नित्यजातं नित्यवामन्यसे मृतं तथापि त्वं महाबाहो नैनं शुचितुमर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्यते न त्वं शुचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तानि धनान्येव तत्तथा परिवेदना आश्चर्यवत् पश्याति कश्चिदेनम् आश्चर्यवत् पदाति तथैव चन्या आश्चर्यवत् चनीनम् अन्यशृणोति शृणोति चैव कश्चित् देहि नित्यम् अबाध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शुचितुमर्हसि स्वधर्मम् अपि सर्वेक्ष्य न विदग्धितुमर्हसि धर्म्याद्धिजुदश्रेयोऽन्यत् न विद्यते यदृच्छाय चोपमानं स्वर्गद्वारम् अपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युधमीदृशम् अतः चेत्त्वम् इमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च इत्थपापम् अपश्यसि अकीर्तिं च भूतानि कतश्चिदेवमं सम्भावितस्य च कीर्तिर्मारनादवित्तिरचते भयदरनादपूर्वं मन्यस्ते येषं च त्वं बहुमातो भूत्वा यस्यासि लाघवम् अवच्छवदंश्च बाहून् वदितश्च मितात्पितः निन्दन्तश्च समर्थ्यं ततो दुःखर्तनं किम् अतो वा पश्यसि स्वर्गं जित्वा वा भुक्ष्यसि महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय वृथनिश्चय सुखादुःखे समे कृत्वा लभालभो जय जयो रघुवराय जुषस्य नैवं पापम् अपश्यसि एषा योगेत्तिनं शृणु बुद्ध्ययुक्तो यया पार्थ कर्मबन्धं प्रहायसि नेहाविनाशुस्ति विद्यते स्वल्पमपि अस्य धर्मस्य त्रयते महतो भयात् बुद्धिरेके कुरु नन्दन बहुशाकस्तिनन्देश बुधायो व्यविधसैनं यामिनं पुष्पितं वाचं प्रवदन्त्यं निरस्तथा वेदवादारता पार्थ नन्यदस्तीति वादिना कमात्मनसकपारा जन्म क्रिया विशेष बाहुलं भोगेश्वर्या प्रकाशनं तयत्तरिततीतशं व्यवसायात्मिका बुद्धि समादो न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मनां यावं नदानि सर्वथा सम्पृक्तके तवान् सर्वेषु वेदेषु ब्रह्मणस्य जीवितः कर्माणि देवाधिकारते मां फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोत्सर्गः योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्यो समोभूत्वा समत्वं योग उच्यते दूरेण कर्म बुद्धियोगधनञ्जय बुधो शरणं वीक्षा कृपणा फलहेतवा बुद्धियुक्तो दुष्कृते तस्माद् योगाय जुर्यस्य योगकर्मासु कौशलम् जन्मबन्धा विनिर्मुक्ता पादं गच्छति अनन्यं यदा ते मोहकालीनं बुद्धिरस्ति तदा गतं शिखिर्वेषं श्रुतिविप्रापिनते यदा स्थितिस्थितश्चला समाभवत् अचाला बुद्धिश्च अर्जुन उवाच स्थितप्रयस्य त्यागमशा समाधिष्ठस्य केशव स्थितादि किं प्रवाश्चेत किमाश्रितव्रजेत किं श्रीभगवानुवाच प्रजाहति यदा कामं सर्वं पार्थ मनोगतम् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेष्वनुनिविघ्नावना सुकृष्टविगतस्पृना वीतरागा भयक्रोधा स्थितधीर्मुनिरुच्यते
यस्सर्वत्र न वीरेण तत्तत्प्रप्यसुभाशुभं न दिनन्ति न तेजस्वी तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते चायं कुर्मुन्गर्षिस्पृशा इन्द्रायणीयशं तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निहरयस्य देहिना रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यथा तु या पुरुषस्य विश्वश्चिता इन्द्रियाणि प्रभवन्ति हरन्ति परशुना तानि सर्वाणि संयम्य युक्ता शीतमं परं पश्येविन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता यः तु विषयं पुंसा सङ्गस्तेषुपजायते सङ्गस्सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति समोहः समोहः स्मृतिविभ्रमः स्मृतिभ्रमबुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तस्तु विषयम् इन्द्रियश्चरम् आत्मवश्यैर्विधेयात्मा प्रसादम् अविगच्छति प्रसादे सर्वदुःखानां हानिरवोक्ष्यते प्रसन्नचेतसो यासु बुद्धिपरया तिष्ठते नष्टिर्बुद्धिरनुक्षश्च न च शान्तिरसन्तस्य कुतः सुखम् इन्द्रियं चरातं न मनोयते नरस्य हरति प्रज्ञां वायुर्नवमिव वशी तस्माद्यस्य महाबाहो निगृहीतानि सर्वेषां इन्द्रियाणीन्द्रियार्भिस्तस्य प्रज्ञा प्रतिष्ठिता न भूतानां नश्यं भजत्यवनि यस्यं जगति भूतानि शनिशपश्यतो मुने अपूर्यामनम् आचलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्वत् तद्वत् कमायं प्रविशन्ति सर्वे ससन्तिमप्नोति न कमकामि विहाय कामं यः सर्वं पुंसश्च चरति निर्माणो ससन्तिम् अविदक्षति एषा ब्रह्मस्थितिः पार्था नैनं प्राप्य विमुह्यति स्थितवस्य सङ्गन्तकालेऽपि ब्रह्मनिर्वाणं ऋच्छति अर्जुन उवाच यस्य चेत् कर्माणस्ते माता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मम निजोषयि केशव व्यमिषेणैव वाक्येन बुद्धिं मोहाय शिव मे तदेकं वद निश्चिता येन श्रेयोऽहमप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन संख्यानां कर्मयोगेन योगिनां न कर्माणमनारम्भान् पुरुषोऽश्नुते न च सन्न्यासनैव सिद्धिं समाधिगच्छति न हि कश्चित् क्षममापि जतु तिष्ठति कर्मेन्द्रियाणि संयम्य सनस्ते मनसा स्मरन् इन्द्रियार्थं विमुक्तात्मा विश्चित् उच्यते इन्द्रियाणि मनसा निहंबरावतीर्जुन कर्मेन्द्रिये कर्मयोगम् अशक्तः न विशिष्यते नियतं कुरु कर्मत्वं कर्मज्यायो हि यत्कर्मणः शरीरं यत्र पीचाते न प्रसिद्ध्येद कर्मणः यज्ञनार्थं कर्माण्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर पूर्ववच पराजति अनेन प्रसिद्ध्यते देवं भवायतमेन ते देवा भवन्तु वा परस्परं भवायन्त श्रेयः परम् अवापस्यत इष्टं भोगं निबोधेव दर्शन्ते यज्ञभाविता तेर्दातं प्रदायद्यो या भुङ्क्ते स्तेन एव सा यज्ञशिष्टाश्टिना सन्तो मुच्यन्ते सर्वदिषु भुञ्जते ते तद्भावये अनाद्भवन्ति भूतानि पर्जन्यद् अनसम्भव यज्ञद्भवति पर्जन्यो यज्ञकर्मसमुद्भव कर्मभ्रमोद्भवं विधि ब्रह्मक्षारणसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं चक्रं ननु परति अगायुरिन्द्रियार्मो जीवति स्वद् आत्मतृप्तश्च मानव आत्मन्येव च सन्तुष्टः विद्यते नैव तस्य कृतेनार्थो न कृतेन कश्चन न च सर्वभूतेषु कश्चिदर्थव्यपश्रया तस्मादशक्तसातानं कार्यं कर्म समाचर अशक्तो याचरं कर्म परम् आप्नोति सदृशा कर्मणेव हि सन्निधिम् अतिष्ठत जनकर्या लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यं यद् अचरति तत्तदेवेतरो जन स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते
न मे कृष्णस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन न नावाप्यन्त नर्तैव कर्मणि यदि हितं जातु कर्माणि तन्त्रिता मम वर्तानुवर्तन्ते मनुष्यपर्तवर्षः कुर्याद् विश्वं तथा शक्तश्चिकीर्षु लोकसङ्ग्रमं न बुद्धिभेदं च नयत् ज्ञानं कर्मसङ्गिनं जोषयत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणाय कर्माणि सर्वशः अहङ्कारविमुदात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयो गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणा समुद्धा सजन्ते गुणकर्मसु तना कृष्णाविदो मन्दन् कृष्णविन्ना विचालयत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो अनुसूयन्तो मुच्यन्ति तेऽपि कर्मभिः ये त्वेतरभ्यासूयन्तो ननुतिष्ठन्ति मे मतं सर्वज्ञानविमुधं स्तन् विधिनस्तनुचेत् सदृशं चेतिस्तेजस्या प्रकृतिर्ज्ञानवानपि प्रकृतिं यन्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्नवासम्मकाचित्तो ह्यस्या परिपन्तिनो श्रेयन् स्वधर्मो विगुणा परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेया परधर्मो भयावः अर्जुन उवाच तथा केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वर्ष्णेय फलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष राजगुणसमुद्भवः महासनो महापाप्मा विद्यैनम् इह वैरिणम् धूमेना व्रियते वानिर्यथादर्शो मलेन च यतोऽल्पिनावृतगर्भस्तथा तेन आवृतम् ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुराणेन च इन्द्रियाणि मनोबुद्धिरव्याष्टिष्टानमुच्यते एतैर्विमोहयत्येषा ज्ञानम् आवृत्य देहिन् तस्मात् त्वमिन्द्रियाण्यतो नियम्य भरतर्षभ अपमानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्यहुरिन्द्रियेभ्यः परं मनसस्तु परबुद्धिर्यो बुद्धे परतस्तु सा एवं बुद्धे परं बुद्ध्वा संस्थाप्यात्मनम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासुरम् श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययम् विवस्वान् मनवे प्राह मनुर्ईश्वाक्षवे ब्रवीत् एवं परम्परा प्राप्तम् इमं ऋजर्षयो विदु सकालनेह महता योगनस्ता परन्तपा स एवायं मया तेद्या योगा प्रोक्ता पुरातना भक्तोऽसि मे सखा चेति रहस्यं ह्येतरुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वता कथमेतद्विजानीयं तमादौ भोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मनि तव चार्जुन तानि अहम् अपि सर्वाणि न त्वं वेत्त परन्तप अजोऽपि सन् अव्ययात्मा भूतानमीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वता त्यक्त्वा देहं पुनर्जन्म नेति ममेति सोऽर्जुन वीतरागभयक्रोधमन्मनाभमुपस्थिता बहवो ज्ञानतपस्या पुतमद्भावमागता ये यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् मम वर्तन्ते मनुष्या पार्थ सर्वशः कंशन्ता कर्मणं सिद्धिं यजन्ता इह देवता क्षिप्रं हि मनुष्यलोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसा तस्य कर्तारमपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मम यो विजानाति
एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैर्पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसे सुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणा अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्मण्य पश्येत् अकर्मणि च कर्मया स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्या सर्वे समारम्भा कर्मसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुद्धि त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रया कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सा निराशीर्यत चितात्मा त्यक्त्वा सर्वपरिग्रहा शरीरं केवलं कर्म कुर्वं नाप्नोति किल्बिषम् यदिर्जलावसन्तुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धो च कृत्वापि न निबध्यते गतासङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञाचरता कर्म समाग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्मग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैव उपजुवति श्रोत्रादीनिन्द्रियाण्यन्ये समामगिषु जुवति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुवति सर्वेन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगाग्नौ जुवति ज्ञानति द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वदया ज्ञानयज्ञश्च यतया संसिद्धव्रता अपाने जुवति प्राणं प्राणे प्राणं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपरायण अपारे नियताहार प्राणं प्रणेषु जुवति सर्वेप्येते यज्ञैर्विदो यज्ञशपीतकल्मषा यज्ञशिष्टामृतभुजो यन्ति ब्रह्म सनातनम् नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजां विदितं सर्वम् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयद्यज्ञाच् ज्ञानयज्ञ परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोहम् एवं यस्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मानतो मयि अपि च रसि पापेभ्यो सर्वेभ्यो पापकृत्तमा सर्वं ज्ञानं प्लवेनैव वृजिनं सन्तरिष्यसि यथा दंसि समिदोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रेण इह विद्यते तत्सर्वं योगसंसिद्धिः कलेनात्मानि विन्दति श्रद्धवान् लभते ज्ञानं तत्परा संयतेन्द्रिया ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धनश्च संशयात्मा विनश्यति नयं लोकोऽस्ति न परो न सुखं संशयात्मना योगो संन्यस्तकर्माणं ज्ञानसञ्चिन संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्सं ज्ञानासीनात्मना चिद्वैनं संशयं योगम् अतिष्ठोत्तिष्ठ भारत श्रीभगवान् उवाच संन्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयस्तु कर्मसंन्यासत्कर्मयोगो विशिष्यते श्री भगवान् वाच संन्यासकर्मयोगश्च निःश्रेयसकरावुभौ तयस्तु कर्मसंन्यासत्कर्मयोगो विशिष्यते ज्ञेयासनित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते संख्ययोगो पृथक् बाला प्रविदन्ति न पण्डिता एकमप्यस्तीति सम्यक् उभयोर्विन्दते फलम् यत् संख्याय प्राप्यते स्थानं तद्योगे अपि गम्यते एकं संख्यं स योगं च य पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुं योगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति
योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्वविद् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलापन् विसृजन् गृह्णन् उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियाण्यर्थेषु वर्तन्ते इति धारयन् ब्रह्मण्यदाय कर्माणि सङ्गं त्यक्त्वा करोति या लिप्यते न स पापेन पद्मपत्रं विभम्बसा कायेन मनसा बुद्ध्या केवलेन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मशुद्धये युक्ता कर्मफलं त्यक्त्वा शान्तिमाप्नोति निष्ठिकम् अयुक्ता कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा संन्यस्यस्ते सुखं वसि नवध्वरे पुरे ते हि नैव कुर्वं न कार्यं न कर्तृत्वं न कर्माणि न कर्मफलसंभोगे नादते कस्यचित् पापं न चैव सुकृतं विभु अज्ञानेनावृतं ज्ञानेन तु तरज्ञानं येषां नाशितम् आत्मना तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परम् तद्बुधयस्तदात्मानस्तन्निष्ठस्तत्परायण गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा विद्याविनयसम्पन्ने ब्रह्मणे गविहस्तिनि सुनिचैव स्वपाके च पण्डिता समदर्शिनः इहैव त्यर्जिता सर्गो येषां सम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद्ब्रह्मनिधे स्थितः न द्विजत् प्राप्य चाप्रियं स्थिरबुद्धिरसमुधो ब्रह्मविद् ब्रह्मणि स्थितः पायस्पर्शेष्वशक्तात्मा विन्दत्यात्मानि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् आक्ष्णयम् आसुते ये हि संस्पर्शजा भोगदुःखयोनय एव ते अद्यन्तवन्त कौन्तेय न तेषु रमते या शोद्धं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्ता सा सुखी नरः योऽन्तः सुखवन्तरामस्ततन्तर्ज्योतिरेव या स योगी ब्रह्मनिर्वाणं ब्रह्मभूताधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषा चिनद्वेदा यतत्मनः सर्वभूताहिते रतः कामक्रोधविमुक्तानं यतिनं यतचेतसम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनं स्पर्शन् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे पूर्वो प्राणापानो समौ कृत्वा नसाभ्यन्तरचारिणो यतेन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायण विगतिच्च भयक्रोधो यः सदा मुक्त एव सा भोक्तरं जज्ञतपसं सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मम शान्तिमृच्छति श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं करोति या सा सन्न्यासी च योगी च नानिरग्निर्न च क्रिया यं संन्यासमिति प्राहुर्योगं तं विधि पाण्डव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्मुख्यं कर्माकारणम् उच्यते योगारूढस्य तस्यैव समाकारणम् उच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदुच्यते उदरेरात्मनात्मानं नात्मनम् अवसादयत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मना बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् चितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तथा मनापमानयो ज्ञानविज्ञानतृप्तात्मा कुतस्थो विजितेन्द्रिय युक्तो इत्युच्यते योगी समालोस्त्रास्मकञ्चन सुहृन्मित्रार्युदासीन मध्यस्थद्विषबन्धुषु सर्वस्वापि च पापेषु समाबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचितात्मा निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मना नात्युच्छ्रितं नातिनीचं चलाजन कुशोत्तरं तत्र एकाग्रं मनः कृत्वा यथाचितेन्द्रियक्रिया उपविश्यासने युञ्ज्याद्योगमात्मा विशुद्धये समं कायाशिरोग्रीवं धारयन्नचलं स्थिरा सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चनवलोकयन् प्रशान्तात्मा विगतप्रियब्रह्मचारी व्रते स्थिता मनः संयम्य मच्चितो युक्त आसीत् मत्परा
युञ्जनेवं सदात्मानं योगी नियतमानसा शान्तिं निर्वाण परमं मत्संस्थं हरिगच्छति न त्यश्नातस्तु योगस्ति न चायकन्तमनश्नता न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति तु कः यदा विनियतं चित्तमत्मन्येवावतिष्ठते निष्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तथा योगिना यत्तचित्तस्य युञ्जतो योगमात्मना यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मानि तुष्टति सुखमत्यन्तिकं यत्तद्बुद्धिग्राह्यम् अतीन्द्रियं वेति यत्र न चैवायं स्थितश्चलति तत्त्वता यं लब्ध्वा चापरं लाभं मन्यते नाधिकं तथा यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्यात् दुःखसंयोगवियोगं योगसंज्ञितं सनिश्चयेन युक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवन् कामं त्यक्त्वा सर्वान् शेषतः मानसर्वेन्द्रियग्रामं विनियम्य समन्तता शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतरात्मन्येवावसं नयेत् प्रशान्ता मनसं ह्येनं योगिनं सुखमुत्तमम् उपैति सन्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जनेवं सदात्मानं योगी विगतकल्मषा सुखेन ब्रह्मसं स्पर्शम् अत्यन्तं सुखमुष्णुते सर्वभूतं यो मं पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मं भजते न स्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः संज्ञेन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् चित्तं स्थितं चञ्चलं हि मनः कृष्ण प्रमतिबलवदृढं तस्याहं निग्रहं मन्ये वयोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनुदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप्त इति मे मति वश्यात्मना तु यतता शक्यो वाप्तुमुपायता अर्जुन उवाच अयति श्रद्धयोपेतो योगश्चलति मानसा अप्राप्य योगसंसिद्धिं कं गतिं कृष्ण गच्छति कचिन्न वाय विप्रस्तश्चिनाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमुग्धो भ्रमणा प्रति एतं मे संशयं कृष्ण चितुम् अर्हस्य शेषतः त्वरन्या संशयस्यास्य चितना ह्युपपद्यते श्रीभगवानुवाच कर्ता नैवेह नमुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा सरस्वती समा शुचिनं श्रीमतं गेहे योगो प्रस्ताविजायते तथा वा योगिनमेव कुले भवति धीमतम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्रातं बुद्धिसंयोगं लभते पूर्वदेहिनं संस्थितो कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सा जिज्ञासुरपि योगस्य शब्दभ्रमति वर्तते प्रयत्नारतमानस्तु योगी संशुद्धकिल्बिषा अनेकजन्म संसिरस्ततो याति परं गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोऽधिका कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतिरन्तरात्मना श्रद्धवान् भजते यो मम समयुक्तातमो मतः श्रीभगवानुवाच मायशक्तमना पर्ता योगं युञ्जन्मरश्रय असंशयं समाग्रमं निताग्नस्य तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ज्ञात्वा नेह भूयो अन्यज्ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चित् मां वेति तत्त्वतः
भूमिरपो नलो वायुकं मनो बुद्धिरेव च अहंकार इत्ययं मे विना प्रकृतिरस्तदा अपरयं नितस्त्वन्यं प्रकृतिं विधि मे परं जीवभूतं महाबाहो यायदं धर्यते जगत् एतद्योनिनि भूतानि सर्वाणीति उपधारय अहं कृष्णस्य जगता प्रभावः प्रलयस्तथा मता परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रवस्मि शशि सूर्ययो प्रणवा सर्ववेदेषु शब्दके पुरुषं नृषु पुण्यो गन्धा पृथिव्यं च तेजश्चस्मि विभावसो जीवनं सर्वभूतेषु तपश्चस्मि तपस्विषु बीजं मम सर्वभूतानां विधि पार्थ सनातनं बुद्धिर्बुद्धिमतम् अस्मि तेजस्तेजस्विनमहम् ये चैव सात्विका भावा रजसस्तमसश्च ये मत एवेति तन्विधि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिर्सर्वम् इदं जगत् मोहितं नाभिजानन्ति मामेव्यपरम् अव्ययम् दैवी गुणमयी मम माया दुरत्यया ममेव ये प्रपद्यन्ते मयन्नितं तरन्ति ते नामं दुष्कृतनो मुद्धा प्रपद्यन्ते न राधम मायया पाहृत ज्ञान असुरं भावमस्कृत चतुर्विधा भजन्ते मम ज्ञानासु कृतुनार्जुन अर्थो जिज्ञासुरर्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं च मम प्रिय उद्धरा सर्व एवैति ज्ञानी त्वत्मैव मे मतम् अस्थिता स हि युक्तात्मा ममेवानुत्तमं गतिम् बहुनं जन्मनमन्ते ज्ञानवं मम प्रपद्यते भास्वितेव सर्वमिति सा महात्मा सुदुर्लभा कामैस्तैस्त्रयहृतज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियममस्ताय प्रकृत्या नियतः स्वया यो यो यं यं तनुं भक्तः श्रद्धयार्चितुम् इच्छति तस्याचलं श्रद्धं तम् एव विद्धिरन्यहम् सा तया श्रद्धया युक्तस्तस्य राधनम् ईहते लभते च तथा कामं नैव विहितं हितम् अन्तवत्तु फलं तेषां न्यभवत्यल्पमेधसं देवं देवाय जोयन्ति मद्भक्तिं अव्यक्तं व्यक्तमपनं मन्यते मम बुद्धय परम भावम सर्वस्व योगमाया समावृता मुद्धयम विजनाति लोकमं आचमाप्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मंति वेदा न कश्चन इच्छाद्वेषा समुतेन द्वन्द्वमोहेन भारत सर्वभूतानि समोहं सर्वे यान्ति परन्तपा येषां त्वात्मागतं पापं जन्मं ते ब्रह्म तद्विदु कृष्णमध्यात्मनं कर्म चाखिलं साधिभूतादिदेवं मम सर्यज्ञं च ये विदु प्रयाणकालेऽपि च मम ते विदुर्युक्तचेत अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तम् अधिदेवं किम् उच्यते हरियज्ञ कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवोकारो विसर्गकर्मसंज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् हरियोग्योऽहमिवत्र देहे देहावृतं वर अन्तकाले च ममेव स्मरन् मुक्त्वा कलेवरं या प्रयाति समद्भावं यत्ति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयर्पिता मनोबुद्धिर्ममेवस्यसि असंशयः अभ्यासयोगयुक्तेन चेतसानन्यगामिना परमं पुरुषं दिव्यं यतिपर्तानुचिन्तयन् कविं पुराणं मनुशासितारम् अनोरणीयं समनुस्मृत्य सर्वस्वदातारमचिन्त्यरूपम् अदित्य प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव
भ्रुवोर्मध्ये प्रज्ञमवेश सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतराग यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते परं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुद्य च मुद्यन्यदात्मना प्राणम् ओमित्येकाक्षरं ब्रह्मव्याहरं मनुनुस्मरं या प्रयाति त्यजं देहं स याति परमं गतिम् अनन्या चेता सततं यो मम स्मरति नित्यसा तस्याहं सुलभा पर्त नित्ययुक्तस्य योगना मामुपेत्य पुनर्जन्म दुःखलायमसस्वत नाप्नुवन्ति मनु परमं गता अब्रह्मा भुवनाल्लोका पुनरावर्तुन अर्जुन ममुपेत्य तु कुन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं तत्तद्भ्रमणो विदु रात्रियुगसहस्रान्तं तिहोरात्रविदो जना अव्यक्तव्यक्तया सर्वा प्रभावन्त्याः रागमे रत्रगाम्य प्रलीयन्ते तत्रैव व्यक्तसंज्ञके भूतग्रामस एवायं भूत्वा भूत्वा प्रलीयते रत्रगामवसा पर्त प्रभवत्याः रागमे परस्तस्मत्तु भवन्यो व्यक्तो व्यक्तात् सनातन यसा सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमं गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं नमः भक्त्या लभ्यस्तनन्यया यस्यन्तस्तानि भूतानि येन सर्वम् इदं दत्ता यत्र काले त्वनावृत्तिम् अवृत्तिं चैव योगिनः प्रयतायन्ति तं अग्निर्ज्योतिरः शुक्ला सन्मसा उत्तरायणं तत्र प्रयत गच्छन्ति ब्रह्मविदो जना धूमो रात्रिस्तथा कृष्ण सन्मसत् दक्षिणायनं तत्र चन्द्रमासं ज्योतिर्योगी प्राप्य निवर्तते शुक्ला कृष्णे गति हेते जगता शाश्वते मते एकया यत्यनावृतम् अन्यया वर्तते पुनः नैते श्रुति पर्तजनन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगो युक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अतेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम् श्रीभगवानुवाच इदं ते तु गुमत्तमं प्रवक्ष्यामि अनुसूयवे ज्ञानं विज्ञानसहितं यज्ज्ञात्वा मोक्ष्यसे सुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षवागमं धर्मं सुसुखं कर्तुमव्ययम् अश्रद्धदानपुरुषा धर्मस्यास्य परन्तप अप्राप्यमं निवर्तन्ते मृत्युसंसारवर्त्मनि माया ततम् इदं सर्वं जगद्व्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थिता न चामत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतप्रेम्णा च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायुर्सर्वत्र गोमहन् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकं कल्पक्षये पुनस्तानि कल्पदो विसृजन्यहम् प्रकृतिं स्वामवस्तभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवासं प्रकृतिर्वसात् न चामं तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवरासीनम् अशक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सा चराचरं हितुरान् अवजानन्ति मम बुद्धमनुष्यं तनुमश्रिता परं भवम् अजानन्तो मम भूतमहेश्वरम् मोगासमोगकर्माणो मोगज्ञानविचेतसा राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिता महात्मनस्तु मम भर्ता दैवं प्रकृतिम् आश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मम यथन्तश्च धृतव्रता नमस्यन्तश्च मम भक्त्या नित्ययुक्त उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञाश्वदाहम् अहम् अश्वदं मन्त्रोऽहम् अहम् एवज्यम् अहम् अग्निरहं हुतं पिताहम् अस्य जगतो माता धाता पितामहः वेद्यं पवित्रम् ओंकार ऋक्समयजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणं सुहृत् प्रभवा प्रलयस्थानं निधानं वितमव्ययम्
तपम्यहम अहम स्पर्शम निगृणम उत्सृजम्य च अमृतं चैव मृत्युश्च सदासक्षाहमर्जुन त्रैविध्यमं सोमपपूतपापा यज्ञेत इष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यं दिवि देव भोगन् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षिणे पुण्यमर्त्यं लोकं विशन्ति एवं त्रयीधर्मम् अनुप्रपाना गतागतं कामकामलभन्ते अनन्यश्चिन्तयन्तो मम ये जना पर्युपास्यते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि ममेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मम अभिजानन्ति तत्त्वनातश्च यन्ति ते यन्ति देवव्रता देवान् पितॄन् यन्ति पितृव्रता भूतानि यन्ति भूत्यज्य यन्ति मध्यजिनोऽपि मम पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तरहं भक्तिपाहृत्यम् अश्नामि प्रयतात्मना शुभा फलेरेवं मोक्ष्यसे कर्मबन्धनाय संन्यासयोगयुक्तात्मा विमुक्तो मम पश्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रिया ये भजन्ति तु मम भक्त्या मयि तेषु चाप्यहम् अपि चेत्सु दुराचारो भजते माम् अनन्यभाक् सरुरेव समन्तव्या सम्यग् व्यवसितो हि सा क्षिप्रं भवति धर्मात्मा शस्वक्षन्तिं निगच्छति कौन्तेय प्रतिजानीय न मे भक्ता प्रणश्यति मम हि भर्ता व्यपश्रित्य येऽपि स्युः पापयोनय स्त्रियो वैश्यस्तथा शूद्रस्तेऽपि यन्ति परं गतिं किं पुनर्ब्रह्मणा पुण्या भक्तरजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मन्मना भव मद्भक्तो मद्दजिमं नमस्कुरु मम वैश्यस्य युक्त एवम् आत्मानं मत्परायणा श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रियमाणय वक्ष्यामि हितकाम्यया न मे विदुसुरगणा प्रभावं न महर्षय अहमादिर्हि देवानं महर्षिणं च सर्वसा यो ममज्जमनादिं च वेति लोकमहेश्वरम् असमुदासमर्थ्येषु सर्वपापममुच्यते बुद्धिर्ज्ञानं समोहा क्षमा सत्यं दमः समा सुखं दुःखं भवो भावो भयं च भयम् एव च अहिंसा समता तुष्टिस्तपोदानं यशो यशा भवन्ति भावभूतानं मत एव पृथग्विधा महर्षया सप्त पूर्वे चत्वारो मनवस्तथा मद्भावमनुष्ठता यशं लोका इमा प्रजा एतां विभूतिं योगं च मम यो वेति तत्त्वता सो विकल्पेन योगेन युज्यते नात्र संशय अहं सर्वस्वप्रभवो मता सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुद्धभावसमन्विता मच्चित्ता मद्गतप्राणा बोधयन्ता परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयन्ति ते तेषामेवानुकम्पर्तमहमज्ञानजं तमानशयं यत्मभवस्तो ज्ञानदीपेन पश्वता अर्जुन उवाच परं ब्रह्मा परं धाम पवित्रं परमं भवन् पुरुषं शाश्वतं दिव्यम् अधिदेवम् अजं विभुम् अहुस्त्वं ऋषयः सर्वे देवर्षिर्नरदस्तथा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये तं मम वदसि केशव न हि ते भगवान् व्यक्तिं विदुर्देवा न दानव स्वयमेवात्मनात्मानं विदतं पुरुषोत्तमा भूतभावान् भूतेषु देवदेवा जगत्पते वक्तुमर्हस्य शेषेण दिव्यह्यात्मा विभूतय याभिर्विभूतिभिर्लोकान् इमं तं व्यप्रतिष्ठति कथं विद्यमहं योगिं तं सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मय विस्तारेणात्मना योगं विभूतं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्यह्यात्मा विभूतय प्रण्यता कुरु श्रेष्ठा नस्त्यन्तो विस्तरस्य मे अहमात्मा गुडकेशा सर्वभूतस्य स्थिता अहमादिश्च मध्यं च भूतानम्
आदित्यानम् अहं विष्णुर्ज्योतिषं रविरस्मि मरीचिर्मरुतम् अस्मि नक्षत्राणाम् अहं शशि वेदाहं समवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां नमश्चै भूतानाम् अस्मि चेतसा रुद्राणां शङ्करश्चस्मि वितशो यक्षरक्षसं वासुनं पावकश्चस्मि मेरुशिकारिणम् अहम् विधिपर्त बृहस्पतिं सेनानिनम् अहं स्कन्दासरसम् अस्मि सागरः महर्षिणं भृगुरहं गिरम् अस्म्यकमक्षरं यज्ञानं जपयज्ञोऽस्मि स्तवरणं हिमालय अश्वता सर्ववृक्षाणां देवर्षिणं च नारद गन्धर्वनं चित्ररात सिद्धानं कपिलो मुनि उच्चैश्रावसम् अश्वानं विधिमम् अमृतोद्भवम् ऐरवातं गजेन्द्रानं नारनं च नराधिपम् अयुधानम् अहं वज्रं दिनौनम् अस्मि कामधुक् प्रजनश्चस्मि कन्दर्प सर्पणम् अस्मि वासुकी अनन्तश्चस्मि नागानं वरुणो व्यादिशम् अहं पितॄणाम् अर्यतं चस्मि यमासंयमितम् अहं प्रह्लादश्चस्मि दैत्यानं कलाकलायतम् अहं मृगानं च मृगेन्दोऽहं वैनतयश्च पक्षिणं पवनापवताम् अस्मि रमशस्त्रभृतम् अहं चासनं माकरश्चस्मि श्रोतसम् अस्मि जानवी सर्गणम् अधिरन्तश्च मध्यं चैवाहम् अर्जुन अध्यात्मविद्यानं वदा प्रवादतम् अहम् अक्षारणम् अकारोऽस्मि द्वन्द्वसमक्षिकश्च अहम् एव क्षयो कालो दाताहं विश्वतो मुखः मृत्युसर्वहरश्चाहम् उद्भवश्च भविष्यतं कीर्तिर्श्रीवक्षनारिणं स्मृतिमेधा धृतिक्षमा बृहत्समातताक्षणं गायत्री छन्दसम् अहं मानसं मार्गशीर्षनं मृतिनं कुसुमाकर द्यूतं चलयतमस्मि तेजस्विनमहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वातरम् अहं वृष्णिनं वसुदेवोऽस्मि पन्दवानं धनञ्जय पुनिनम् अप्यहं व्यास कविनम् उसन कवि दण्डो दमयतम् अस्मि नीतिरस्मि जिगीषितं मौनं चैवस्मि गुह्यानं ज्ञानं ज्ञानावतम् अहं यच्चापि सर्वभूतानां बीजं तरहम् अर्जुन न तरस्ति विनश्यन्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एषा तुदेशता प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमद् ऊर्जितम् एव वा तत्तदेवावगच्छ त्वं मम तेज अंशसम्भवम् अथवा बुहुनेतेन किं ज्ञातेन तव अर्जुन विस्तव्याहम् इदं कृत्स्नम् एकांशेन स्थितो जगत् अर्जुन उवाच मद् अनुग्रहाय परमं गुह्यम् अध्यात्मसंज्ञितं यत्त्वक्तं स्वजस्तेन मोहयं विगतो मम भवप्ययो हि भूतानां श्रोतो विस्तरसो मया त्वता कमलपत्रक्ष महत्म्यमपि च व्ययम् एवमेतद्यतत्त्वतम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्चक्षुं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे तं दर्शयत्मन अव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथसहस्रशः ननुविधानि दिव्यानि नानावर्णाकृतीनि च पश्यदित्यं वसुन् रुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत इहैकस्थं जगत्कृत्स्नं पश्यद्य सचराचरं मम देहे गुदाकेश यश्चन्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमैश्वरम् सञ्जय उवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पर्ताय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्यभरणं दिव्यनेकोद्यतं द्विदं दिव्यमल्यं वराधरं दिव्यगन्धानुलेपनं सर्वश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपत् उत्थिता यदि भासदृशी सा स्याद्भासस्तस्य महात्मना तत्र एकष्टं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पन्दवस्तदा तथा सा विस्मयविस्तो हृष्टरो मा धनञ्जय प्रणम् अर्जुन उवाच
पश्यामि देवं स्तव देवदेहे सर्वं तथा भूतविशेषसङ्गं प्रमाणमीशं कमलासनस्थं ऋषिं च सर्वान् उरुगंश्च दिव्यन् अनेकबहुधरवक्त्रनेत्रं पश्यामि तं सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गादिनं चक्रिणं च तेजोरसिं सर्वतो दीप्तिमन्तम् दीप्तानलर्काद्युतमाप्रमेयं तमक्षरं परमं वेदितव्यं तमस्य विश्वस्य परं निधानं तमव्यय शाश्वतधर्मगोप्ता सनातनस्तं पुरुषो मत मे अनादिमध्यन्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि तं दीप्तहुतस्य वक्त्रं स्वतेजसा विश्वमिदं तपन्तं द्यावपृथिव्योरिदम् अन्तरं हि व्याप्तं त्वयैकेन तिसश्च सर्वा दृष्ट्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्रवर्तितं महात्मन् अमीहितं सुरसङ्गविशन्ति केचिद्भीता प्रञ्जलयो गृह्णन्ति स्वस्तिदुक्ता महर्षिसिद्धसङ्गा स्तुवन्ति तं स्तुतितः प्रक्षलाभि रुद्रादित्या वसवो ये च सद्या विश्वेस्विनो मारुतश्च स्म पश्चात् गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति तं विस्मयविचैव सर्वा रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुरूपादं बहुधरं बहुदंस्त्रकरालं दृष्ट्वा लोकप्रव्यातितस्तताहं नभास्पृशं दीप्तमनेकवर्णं व्यताननं दीप्तविशालनेत्रं दृष्ट्वा हितं प्रवर्तितन्तरात्मा धृतं निबद्धं समं च विष्णो संस्त्राकृलानि च निर्मुखानि दृष्ट्वैव कलानालसमीभानि दिशो न जाने न लभे च शर्मा प्रसिद्धदेवेश जगन्निवास अमी च त्वं दर्तरस्त्रस्य पुत्रा सर्वे समभावनिपालसंज्ञै भीष्मो द्रोणसुतपुत्रस्तथासो सहस्य मध्ये वक्त्राणि ते त्वारमना विशन्ति दंस्त्रकरलानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमङ्गै यथा नदीनं बहवोऽम्बुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यविवर्जिलन्ति यत्रा प्रतितं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशन्ति लोकस्तवापि वक्त्राणि समृद्धवेगा लेह्लियासे ग्रसमानसमन्तल लोकन् समाग्रन् विरनिर्ज्वलद्भिः तेजोभिरपूर्य जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो अज्ञाहिमेको भवनुग्ररूपो नमोऽस्तु ते देववरा प्रसिद्ध विज्ञातुमिच्छामि भवन्तमद्यं न हि प्रजानामि तवा प्रवृत्तिं श्रीभगवान् कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकन् समाहर्तुमिह प्रवृत्ता ऋतेऽपि त्वं न भविष्यन्ति सर्वे यद्विष्टिता प्रत्यनीकेषु योद्धा तस्मात्त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व रजं समृद्धं मयैवैते निहता पूर्वमेव निमित्तिमात्रं भव सर्वसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथन्यम् अभियोध्य वीरन् मया हतं तं जहिमा व्यतिष्ठ युद्धस्य चित्ते तृणे सपत्नन् सञ्जय उवाच एता श्रुत्वा वचनं केशवस्य कृतञ्जलिर्वेपमाना किरीटी नमस्कृत्वा भूय एवाह कृष्णं सद्गद्गरं वीतभिता प्रणम्य अर्जुन उवाच स्थाने ऋषिकेशतवापकृत्य जगत्प्रहृष्यत्यनुरज्यते च रक्षंसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा कस्मश्च तेने नमरेन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवा पुरुषा पुराणस्तमस्य विश्वस्य परं निधानं वेदासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वयोर्यमोऽग्निर् प्रजापतिस्त्वं प्रपितास्महश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूतो सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव सर्वत एव सर्व
अजानतमहिमानं तवेदं मया प्रमादत् प्रणयेन वापि यज्ञावहासर्तमसत्कृतोऽसि विहारशयासनभोजनेषु एको तवापि अच्युतो तत्समक्षं तक्षामयि त्वम् अहम् अप्रमेयं पितासि लोकस्य चराचरस्य तमस्य पूज्यश्च गुरुर्गरीयन् न तत्समोऽस्त्यभ्यधिका कुतन्यो लोकत्रयप्राप्तमिव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वम् अहम् ईशमित्यं पितेव पुत्रस्य सखेव सख्यु प्रिया प्रियस्यार्हसि देव श्रोतम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा पयेन चाप्रावृतितं मनो मे तदेव मे दर्शय देवरूपं प्रसिद्धदेवेश जगन् किरीटिनं गारिनं चक्रहस्तं इच्छामि त्वं द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सस्वभो भव विश्वमूर्ति मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वमनन्तमद्यं यन्मे त्वरन्येन निर्दिष्टपूर्वं न वेदयज्ञातयनिर्न दानैर्न चाक्रियाभिर्न तपोभिरुग्रैः माते व्यथा मा च विमुग्धभावो दृष्ट्वा रूपं घोरमिदं ममेदं व्यपेतबिभृतमना पुनस्तं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यार्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयम् आस भूय आश्वासयम् आस च पीतमेनं बुद्ध्वा पुनः सौम्यवपुर्महात्मा दृष्ट्वेदं मनुष्यं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृता सचेता प्रकृतिं गता सुदुर्दर्शमिदं रूपं दृष्टवानस्यं मम देवप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणा नाहं वेदेर्न तपसा न दानेन न चेज्जया शक्येवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेवं विदो अर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रविष्टुं च परन्तप अर्जुन उवाच एवं सततयुक्ता ये भक्तस्तं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमा श्रीभगवान् उवाच मायावेश्य मनो ये मम नित्ययुक्त उपासते श्रद्धया परयोपेतस्ते मे युक्ता तमा मता ये त्वाक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुतस्थम् अचलं ध्रुवम् संयम्येन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूताहिते रता क्लेशोऽधिकातरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्त हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि संयस्य मत्परा अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि नाचिरात् भर्ता मायावेशितचेतसां मयैव मानदत्स्व मयि बुद्धिं निवेशय निवासिष्यासि मायैव अता ऊर्ध्वं न संशय अता चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो ममिप्चाप्तुं धनञ्जय अभ्यासेऽभ्यासमर्थोऽसि मत्कर्मफलमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि मैत्रा करुण एव च निर्ममो निरहङ्कार समादुका सुखशमी सन्तुष्टा सततं योगी यतात्मा दृढनिष्ठया मयर्पिता मनोबुद्धिर्यो मद्भक्ता समे प्रिय यस्मान्न द्विजते लोको लोकान्न द्विजते च या हर्षमर्षभयोद्वेगैर्मुक्तो या सा च मे प्रिय अनपेक्षा शुचिर्दक्षा उदासीनो गताव्यता सर्वरम्भा परित्यागी यो मद्भक्ता समे प्रिय यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभा परित्यागी भक्तिमान्या समे प्रिय समाशत्रौ च मित्रे च तथा मानापमानयो शीतोष्णा सुखदुःखेषु समासङ्गा विवर्जिता
तुल्या निंदा स्तुतिर्मौनी संतुष्टो येन केनचित् अनिकेता स्थिरा मतिर्भक्तिमान् मे प्रियो नरा ये तु धर्मामृतमिदं यतोक्तं पर्युपासते श्रद्धदान मत्परमा भक्तस्तेतीव मे प्रिया प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुम् इच्छामि ज्ञानं ज्ञानेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदा क्षेत्रज्ञं च इमं विधि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यदृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिव्यक्तमेव च इन्द्रियाण्यदेशकं च पञ्चेन्द्रियगोचर इच्छद्वेषा सुखं दुःखं सङ्गतश्चेतनाधृति एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमनित्वम् अधम्बित्वम् अहिंसा क्षन्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मा विनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् अशक्तिरनभिष्वङ्गा पुत्रधारा गृहादिषु नित्यं च समत्वम् इष्टनेष्टोऽपि तिष्ठसु मयि चनन्ययोगेन भक्तिरव्याभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञानं नित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानम् इति प्रोक्तम् अज्ञानं यतोऽनत ज्ञेयं यत् तत् प्रवक्ष्यामि यत् ज्ञात्वामृतम् आश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणि परं तत् सर्वतोक्षीशिरोमुखम् श्रुतिमाल्लोके सर्वम् आवृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वत्तद्विज्ञेयं दूरस्थं चन्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च चितं भूतभर्तृ च तज्ज्ञेयं कृष्णप्रभविष्णु च ज्योतिषमपि तज्ज्योतिस्तमसा परम् उच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्वविष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त तद्विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकरं च गुणंश्चैव विधि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषा सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषा प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजन्गुणान् कारणं गुणसङ्गोष्य सरासद्योनिसन्मसु उपद्रष्टानुमन्ता च भर्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषो परा य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न सा भूयो विजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये संख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवम् अजानन्तः श्रुतवनेभ्ये पासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणा यत् संजायते किंचित सत्वं स्थवारजंगमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विधि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनाश्यन्तं या पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नश्यत्मनात्मानं ततो याति परं गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वसा य पश्यति तदात्मनम् अकर्तारं च पश्यति यदा भूता पृथग्भावम् एकस्थम् अनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वं निर्गुणत्वात् परमात्मायमव्ययम् यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्र विस्थितो देहे तथात्मा लोपयिप्यते एका प्रकाशन्ते एका क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाशयति भारत क्षेत्रे क्षेत्रज्ञयोरेवम् अन्तरं ज्ञानचक्षुषा
श्रीभगवानुवाच परं भूया प्रवक्ष्यामि ज्ञानानं ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परं सिद्धि इतो गता इदं ज्ञानमुपश्रित्य मम सधर्म्यमागता सर्गेऽपि नोपजायन्ते प्रलये व्यथन्ति मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवा सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति तासां ब्रह्म महद्योनिरहं बीजा प्रदापिता सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भव निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकम् अनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रगात्मकं विद्धि कृष्णसङ्गासमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्तज्ञानजं विद्धि मोहनं सर्वदेहिनं प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे सञ्जयति रजा कर्माणि भारत ज्ञानमावृत्य तु तमा प्रमादे सञ्जयत्युत राजस्तमश्च विभूय सत्त्वं भवति भारत रजा सत्त्वं तमश्चैव तमासत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्याद्विवृतं सत्त्वमित्युत लोभा प्रवृत्तिररम्भा कर्मणम् असमस्पृहा रजस्थितानि जयन्ते विवृते भरतर्षभ अप्रकाशो प्रवृत्तिष्ठा प्रमादो मोह एव च तमस्थितानि जायन्ते विवृते कुरुनन्द निरासत्वे प्रवृते तु प्रलयं याति देहभृत्तदोत्तमा विरहं लोकम् अमलं प्रतिपद्यते ततसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमसि मृतजोनिषु जायते कर्मणा सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसं फलं सत्त्वत् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहो तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जगन्यगुणवृत्तिस्ता अधो गच्छन्ति तामसा नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्चापरं वेति मद्भावं स्वधिगच्छति गुणानेतान् अतीत्यात्रीन् देहि देहा समुद्भवं जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमाश्नुते कैर्लिङ्गस्त्रीन् गुणान् एतान् अतीतो भवति प्रभो किम् आचर कथं चैतं स्त्रीन् गुणान् अतिवर्तते प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डवा न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनो वरासीनो गुणैर्यो न विचल्यते गुणा वर्तन्त इत्येवं योऽवतिष्ठति नेङ्गते समादुका सुखा स्वस्था समलोष्टा स्मकञ्चना तुल्या प्रिया प्रिय धीरस्तत्य निन्दात्मसंस्तुति मानपमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयो सर्वरम्भ परित्यागी गुणातीता स उच्यते मम च यो व्यभिचारेण भक्तियोगेन सेवते सा गुणं समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्वावयस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च श्रीभगवान् ऊर्ध्वमूलं मदशाकम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसृतस्तस्य शाखा गुणा प्रवृद्धा विषया प्रबाला अधश्च मूल्यानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वार्थमेनां सुविरुद्धमूलम् असङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यं यस्मिन् गता नानिवर्तन्ति भूय तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसृति पुराणी निर्वाणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकाम द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञे गच्छन्त्यमुक्ता पदमव्ययं तत् न तद्भासयते सूर्यो न शाशुङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममायवंशो जीवलोके जीवभूता सनातन मनसस्तानीन्द्रियाणि प्रकृतिस्थानि कर्षति
शरीरं यदवाप्नोति यच्चाप्युत्क्रमेश्वर गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च तस्यानं घ्राणम् एव च अधिष्ठाय मनश्चायं विषयन् उपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जनं वा गुणान्वितं विमुद्रानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवा स्थितं यतन्तोपकृतात्मानो नैनं पश्यन्त चेतसा यदादित्यगतं तेजो जगद्भासयते किलं यच्चन्द्रमासि यच्चग्नो यत्तेजो विधिमामकम् अमाविश्य च भूतानि धरयम्यहं च स उष्णामि च सधी सर्वास्वमो भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रिता प्राणापानसमायुक्ता पचम् अन्नं चतुर्विधम् सर्वस्व चाहं हृदि सानिविष्टो मता स्मृतिर्ज्ञानपोहनं च विरिष्ट सर्वैरहम् एव वेद्यो वेदान्तकृद्वेदवेद एव चाहम् द्वाव इमो पुरुषो लोके क्षरश्चक्षर एव च क्षर सर्वाणि भूतानि कुतोऽस्थोऽक्षर उच्यते उत वा पुरुषस्त्वन्या परमात्मेति उदाहृता यो लोकत्रयम् अविश्या विवर्त्य अव्यय ईश्वर यस्मच्छरम् अतीतोऽहम् अतोऽस्मि लोके वेदे च इति गुह्यतमं शस्त्रम् इदम् उक्तं मया नघा एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतश्च भारत श्रीभगवानुवाच अपायं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थिता स्वाध्यायस्तप अर्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनं दया भूतेष्वलो लुप्त्वम् अर्दवं ह्रीरचापलम् तेजस्वमादृतिर्शोचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भोदर्पोऽभिमानश्च क्रोधः परुषम् एव च अज्ञानं च विजातस्य भर्तसम्पादम् असुरीं दैवी सम्पद् विमोक्षाय निबन्धायासुरमत मासु च सम्पदं दैवीम् अभिजातोस् द्वौ भूतः सर्गो लोकेऽस्मिन् दैव असुर एव च दैवो विस्तारसा प्रोक्ता असुरं भर्तमेष प्रवृत्तिं न च निवृत्तिं च जना न विदुर आसुर न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् इदं दृष्टिमवस्तभ्य नस्तात्मानो लब्धबुद्धय प्रभवन्त्युग्रकर्माणा क्षयाय जगतो हितः कामम् आश्रित्य दुष्पूरं दम्भमानमदन्विता मोहात् गृहीत्वा सद्ग्राहन् प्रवर्तते शुचिप्रथा चिन्तामपरिमेयं च प्रलयन्तमुपश्रिता कामोपभोगपरमा एतावत् इति निश्चिता आसपासा सतिर्बद्धा कामक्रोधपरायणा इहन्ते कामभोगार्थम् अन्यायनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्रप्से मनोरथम् इदम् अस्तिदम् अपि मे भविष्यति पुनर्धनम् असौ माया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बालवन् सुखी अद्यो बीजानावन् अस्मि कन्योस्ति सदृशो मया यक्षे दस्यामि मोदिष्य इत्थज्ञानविमोहिता अनेकचित्रविबन्ता मोहजालसमावृता प्रसक्तकामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितस्तब्धदानमानमदन्विता यजन्ते नाम यज्ञैस्ते तं विना विद्धिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता ममात्मा परदेहेषु प्रद्विषन्तोऽप्यसूयका तमहं द्विशता क्रूरन् संसरेषु नराधमं क्षिपं यजस्रम् अशुभम् असुरीष्वेव योनिषु आसुरीं योनिमपनामुद्ध जन्मनि जन्मनि मम प्रप्यैव कुन्तेया ततो यन्त्यादमं गतिं त्रिविधं शिशिरं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजत् एतैर्विमुक्तकुन्तेया तमोद्वारैस्त्रिभिर्नरा अचरत्यात्मनाश्रयस्ततो याति परं गतिम् यशास्त्रविद्धिमुत्सृज्य वर्तते कामकारता न सा सिद्धिमवाप्नोति न सुखं नो परं गतिम्
तस्मात् शास्त्रं प्रमाणं ते कार्यकार्य व्यवस्थितो ज्ञात्वा शास्त्र विधानोक्तं कर्म कर्तुम् इहासि। अर्जुन उवाच ये शास्त्रवृत्तिम् उत्सृज्य यजन्ते श्रद्धयान्विता तेषां निष्ठा तु का कृष्ण सत्त्वम् अहो रजस्तमा। त्रिविधा भवति श्रद्धा देहिनं स्वस्वभावजा सत्त्विकी रजसी चैव तमसि चेति तं शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यत् श्रद्धा स एव सा। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जना दम्भाहंकार आयुसत्वा बलारोग्य सुखा प्रीति विवर्धना रस्या स्निग्धा स्थिरा हृदय आहार सात्विका प्रिया कत्वम्ला लवनत्युष्णा तीक्ष्ण रुक्षा विदाहिना आहार रजसस्येस्ता दुःख शोकामय प्रदा यतायमं गतरसं पूर्ति पर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफालकं शिबिर्यज्ञो विदिदिष्टो न युज्यते यस्तव्यमिवति मनस्समाधाय च सात्विका अभिसन्धाय तु फलं धर्मार्थमपि चैव यत् युज्यते भरता श्रेष्ठ तं यज्ञं विधिराजसम्। मंत्रहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विज गुरुप्रज्ञा पूजनं शौचमर्जवं ब्रह्मचर्यम् अहिंसं च शरीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यासनं चैव वन्मयं ताप उच्यते मानप्रसादसं यत्त्वं मौनम् आत्मा विनिग्रहः भावासं सुहृत्ये तत्तपो मानसम् उच्यते श्रद्धया पर्यातप्तं तपस्तत्त्रिविधं नरै अफलाकाङ्क्षिभिर्युक्तः सत्त्वं परिचिक्षितः सत्कारं यते तद् इह प्रोक्तं रजसं चालमध्रुवं मुदा ग्रहणेनात्मनो यत् पदाय क्रियते तपा परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं दीयते अनुपकारिणि देशकाले च पत्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलम् उद्दिश्यते पुनः दीयन्ते च परिक्लिष्टं तद्दानं रजसं स्मृतम् अदेशकाले यद्दानम् अपत्रेभ्यश्च दीयते असत्कृतम् अविज्ञातं तत्तामसमुदाहृतम्। ओम तत्सत् इति निर्देशो ब्रह्मणस्त्रिवृद्धा स्मृता ब्रह्मणस्तेन वेदश्च यज्ञश्च विहिता पुरा तस्मादोमित्युदाहृत्य ज्ञान प्रवर्तन्ते विरानोक्ता सततं ब्रह्मवादिनं तरित्यनभिसन्धाय फलं यज्ञ तपक्रिया दानक्रियश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येव विधीयते अश्रद्धया हुतं धतं तपोस्तप्तं कृतं च यत् अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशि निषूदन श्रीभगवानुवाच कं यानं कर्मणं न्यासं संन्यासं कवयो विदु सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा त्याज्यं दोषावरित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यम् इति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो हि पुरुषव्यग्र त्रिविधा सम्प्रकृतिति यज्ञदानतपः कर्म नित्याज्यं कर्म एव तत् यज्ञदानं तपश्चैव पवनामि मनीषिणम् एतन्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मातम् उत्तमम् नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहत्तस्य परित्यागस्तमसा परिकीर्तितः
तुकमित्येव यत्कर्मा कायक्लेशभयत्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव स त्यागस्त्यत्विको मतः न द्वेष्टकुशलं कर्म कुशले अनुसज्जते त्यागी सत्त्वो समाविष्टो मेदवी छिन्न संशय न हि देहाभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स त्यागित् अभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणा फलं भवत्यत्यागिनं प्रीत्या न तु सन्न्यासिनं क्वचित् पञ्चैतन्महाबाहो करणानि निबोध मे संख्ये कृतन्ते प्रोक्तानि सिद्धये सर्वकर्मणम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधश्च पृथक् चेष्टा दैवं चैवत्र पञ्चमं शरीरवन्मनोभिर्यत् कर्म प्रारभ्यते पञ्चैततस्य हेतवः तत्रैव सति कर्तारम् आत्मानं केवलं तु या पश्यत्यकृतबुद्धित्वान्न सा पश्यति धुर्मति यस्या नहङ्कृतो भावो बुद्धिर्यस्या न लिप्यते हत्वापि सा इमाल्लोकं न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविधा कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिदैवा गुणभेदता प्रोच्यते गुणसंख्याने यतावत् शृणुतन्यपि सर्वभूतेषु येनैकं भावमव्ययमा ईक्षते यविभक्तं विभक्तेषु तज्ज्ञानं विधि सात्विकं पृथक्त्वेन तु यज्ज्ञानं नानाभावं पृथग्विधं वेति सर्वेषु भूतेषु तज्ज्ञानं विधि राजसं यत्तु कृष्णावरकास्मिन् कार्ये शक्तं महैतुकं तत्कर्तावरल्पं भज तथमसमुदाहृतं नियतं सङ्गृहीतम् अरागद्वेषता कृतम् अफालप्रेप्सुना कर्म यत्तत् सात्विकम् उच्यते यत्तु कामेप्सुना कर्म सहङ्कारेण तवा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसम् अनपेक्षा सपौरुषं मोहारावते कर्म यत्तत् तामसमुच्यते मुक्तसङ्गो नहंवादी धृत्युत्साहः समिन्वता सिद्ध्यासिद्ध्यो निकारो कर्तसात्विक उच्यते रागी कर्मफलप्रेप्सुर्लुप्तो हिंसात्मको शुचि हर्षशोकान्विता कर्ता रजसा परिकीर्तिता अयुक्ता प्रकृतस्तब्धास्ततो नैष्कृतिको लसा विषादी दीर्घश्रोत्री च कर्ततमस उच्यते बुधैर्वेदां धृतश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कर्ये भये बन्धं मोक्षं च ये वेति बुद्धिः सा पार्थसात्विकी यया धर्मम् अधर्मं च कार्यम् एव च अयतावत् प्रजानाति बुद्धिः सा पार्थराजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतं च बुद्धिः सा पार्थतामसी तृतीया यया धारयते मनः प्राणेन्द्रिया क्रिया योगिन्यद्य विचारिण्या धृतिः सा पार्थसात्विका यया तु धर्मकामर्थं धृत्य धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थराजसी सुखं त्रिविधं शृणु मे भरतर्षभ अभ्यासभ्रमते यत्र दुःखं च निगच्छति यत्तरग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगाद् यत्तद् अग्रे मृतोपमं परिणामे विषम् इव तत्सुखं रजसं स्मृतम् यराग्रे चनुबन्धे च सुखं मोहनमात्मना निद्रालस्य प्रमादोतं तत्तामसमुदाहृतं न तत् अस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिषत्रिभिर्गुणैः ब्राह्मणक्षत्रियाविषं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभविर्गुणैः समोधमस्तपा शौचं क्षन्तिरर्जवम् एव वा ज्ञानं विज्ञानमस्तिक्यं प्रमाकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानम् ईश्वरभावश्च क्षत्रं कर्म स्वभावजं कृषिगोरक्ष्य विद्युज्यं वैश्यकर्म स्वभावजं परिचत्यात्मकं कर्म शूद्रस्यापि स्वभावजं
स्वे स्वे कर्मण्यभिर्यता संसिद्धिं लभते नरः स्वकर्मनिरता सिद्धिं यथा विन्दति तच्छृणु यथा प्रवृत्तिर्भूतानां येन सर्वम् इदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणा परधर्मात् स्वनुष्ठितिः स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषम् अपि न त्यजत् सर्वरम्भा न हि दोषेण धूमेनाग्निरिवावृतः अशक्तबुद्धिर्सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यं सिद्धं परमं सन्न्यासिनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठज्ञानेषु या परा बुद्ध्या विशुद्धया युक्तो यत्मानं नियम्य च श्रद्धादिं विषयं त्यक्त्वा रागद्वेषविधस्य च यथा कायमानस ध्यानयोगपरो वैराग्य अहंकारं लभक्रोधं पराग्रहं विमुच्य सन्तो ब्रह्मभूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचति न काङ्क्षति समा सर्वेषु भूतेषु मद्भक्तिं लभते पदं भक्त्या न विजानाति यावन्नक्षितः ततो मां तो ज्ञात्वा विशते तत्परन्तः सर्वकर्माणि अपि सदा कुर्वनो मद्यपश्रय मत्प्रसादर्वाप्नोति शाश्वतं पदमव्ययम् चेतसि अन्यकर्माणि मयि सन्न्यासमत्परा बुद्धियोगम् अपश्रता मच्चित्ता सर्वदुर्गाणि मत्प्रवहितरिष्यते अतः चित्तम् अहङ्कारं न श्वसिषु यत् अहङ्कारमाश्रित्य न नृत्य इदमन्यसे मिथ्यासि व्यावशष्ट प्रकृतिश्च स्वभावजनकौन्तेय निबद्धा सर्वकर्मणा कर्तुं निहस्यि स्मृन्मोदकरिष्ये यस्य पितात् ईश्वरा सर्वभूतानां हृदये ज्ञानचिष्टते प्रणनं सर्वभूतानि तामेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमज्ञातं गुह्याद्गुह्यतरं मया विस्मृत्यैतत् अशश्चेन यथेष्टे सा तथा कुरु सर्वगुह्यतमं भूया शृणु मे परमं वचा इष्टोऽसि मे धृतम् इति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि सत्यं ते प्रतिजानो प्रियोऽसि मे सर्वधर्मान् परित्याज्य ममेकं शरणं व्रज अहं तं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाश्रुश्रूषवे वाच्यं न चामम्यो भृशायते य इदं परमं गुह्यं मद्भक्तिष्वभिधास्यते भक्तिं मयि परं कृत्वा मम एवष्यति संशया न चास्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमा भविता न च मे तस्मात् अन्या प्रियतरो भुवि अदेश्यते च या इमं धर्म्यं संवादमव्ययो ज्ञानयज्ञेन तेनाहम् इष्टास्यमिति मे मतः श्रद्धवान् न सूर्यश्च श्रेयरपि यो नरः सोऽपि मुक्तः शुभलोकान् प्राप्नुयात् पुण्यकर्मणं क्वचित् एतत् श्रुतं पार्थ त्वया कीग्रेण चेतसा क्वचित् अज्ञानसमोहः प्रनिष्टः सर्वम् अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रसादात् मया च्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वसुदेवस्य पार्थस्य च महात्मना संवादमिमम् अश्रोषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद् गुह्यम् अहं परं योगं योगेश्वरात् कृष्णात् साक्षात्कर्ता यथा स्वयं राजन् संस्मृत्य संवादम् इमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपम् अद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरा कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो बुद्धिर्ध्रुवा नेत्रिमतिर्मम। श्रीमद् भागवत गीता की जय। गौर प्रेमानंदे।